सर्वेभ्यः कक्षार्थं स्वागतम्। येनाक्षरसमां नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं मयि पाणिनये नमः। येन धौता गिरः पुंसां बलैः शब्दवारिभिः समश्चात् ज्ञानजं भिन्नं तस्मै पाणिनये नमः। ज्ञानान्तस्य लोकस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। अथ शब्दानुशासनम्। अथ माहेश्वराणि सूत्राणि अयुण् लृक् एवोङ् यौज् अयवर्ट् लण् यमगणनं जभञ् घटधश् जपगडदश् ठ फ छ ठ थ छटतौ कपज शसर् हल् इति माहेश्वराणि सूत्राणि. So today we'll have the revision first and then the teaching session. So those who would like to chant the second pada, kindly raise your hand. ये द्वितीयपादं वक्तुमिच्छन्ति कृपया हस्तमुन्नयन्तु. सन्दाला पद्मावती. राम श्रूयते न? अहं दृष्ट्वा वदामि वा? कण्ठस्थीकृतं वा? आम्, सर्वं कण्ठस्थीकृतम् अस्ति। कण्ठस्थीकृतं चेत् अदृष्ट्वा एव वदतु. गाङ्कुटादिभ्यो निननित विजयित विभाषोर्नोः सार्वधातुकमपि तु असंयोगालिटकितो इति भवतिभ्यांश्च मृड मृद बुध कुश क्लिश वद वसक्त्वा रुध विद मुष ग्रहिस्वपि प्रत्यसंश्च इकोझल् फलन्ताश्च लिङ्शिचावात्मनेपदेषु हलन्ताच्छ लिङ्शिचावात्मनेपदेषु लिङ्सिचावात्मनेपदेषु उश्च वागमः हनसि च यमो गन्धने विभाषोपयमने स्थाघोरिच नक्त्वा सेत् निष्ठाशिं स्विदिमिदिक्ष्विदिदृशः मृषस्थितिक्षायाम् उदुपदाद्भावादिकर्मणोऽन्यतरस्याम् उदुपदाद्भावादिकर्मणोरन्यतरस्याम् पूनक्त्वाच नोपधात्तफान्ताद्वा नोपदात्तफान्ताद्वा सम्यक् वा? नोपदात्तफान्त वञ्चि लुञ्चितश्च. एकविंशतिः अभवत्. धन्यवादः. सम्यक् उक्तम्. धन्यवादः. नेक्स्ट् गीर्वाणी. अहं दृष्ट्वा एव वक्तुं शक्नोमि महोदय, वक्तुं शक्नोमि. चिन्ता न. रुञ्चि लुञ्चि एकविंशत्याः वदामि. उदुपदाद्भावादिकर्मणोरन्यतरस्यां पुङ्क्त्वाच नोपधात्तफान्ताद्वा There is no fa in Sanskrit. There is no fa in Sanskrit. नोपदात्तफान्ताद्वा. सम्यक् वा महोदय? नोपदात्तफान्ताद्वा
वञ्चिलुञ्चियुतश्च तृषि कृषेः काश्यपस्य रलो व्युपदाद् संश्च ऊकालोज्झ्रस्वदीर्घप्लुतः अचश्च उच्चैरुदात्तः नीचैरनुदात्तः समाहारस्वरितः तस्यादित उदात्तमर्थस्वम् एकश्रुतिदूरात् सम्बुद्धौ यज्ञकर्मण्यजपन्यङ्खासामसु यज्ञकर्मण्य जपन्यूखसामसु यज्ञकर्मण्यजपन्यूखसामसु उच्चैस्तरां वा वषट्कारः विभाषा छन्दसि न सुब्रह्मण्यायां स्वरितस्य तूदात्तः देवब्रह्मणोरनुदात्तः स्वरिताः संहितायामनुदात्तानाम् उदात्तस्वरितः परस्य सन्नतरः अपृक्त एकाल् प्रत्ययः तत्पुरुषः सम्यक् भगिनि समानाधिकरणः कर्मधारय धन्यवादः धन्यवादः सम्यक् श्रीकृति नमस्कारः महोदय। नमस्कारः अप्रत्य एकाल् प्रत्ययः तत्पुरुषः समानाधिकरणः कर्मधारयः प्रथमानिर्दिष्टं समास उपसर्जनम् एकविभक्ति च पूर्वनिपाते एकविभक्ति चापूर्वनिपाते अर्थवदधातुरप्रत्ययः प्रातिपदिकम् कृत्ताद्धितसमासाश्च ह्रस्वो नपुंसके प्रातिपदिकस्य गोस्त्रियोरुपसर्जनस्य लुक्तद्धितलुकि इत्गुण्याः लुपियुक्तवत् व्यक्तिवचने विशेषणानां च जातेः तदशिष्यं संज्ञा प्रमाणत्वात् लुब्योगाप्रख्या महोदय तत् किं महोदय? लुब्योगाप्रख्याणात् योगप्रमाणे च तदभावे दर्शनं स्यात् प्रधानप्रत्ययार्थवचनम् अर्थस्यान्यतरत्वात् वचनमर्थस्यान्यप्रमाणत्वात् प्रधानप्रत्ययार्थवचनमर्थस्यान्यप्रमाणत्वात् कालोपसर्जने च तुल्यं जात्याख्यायाम् एकस्मिन् बहुवचनमन्यतरस्याम् अस्मदोद्वयोश्च फल्गुनी प्रोष्ठपदानां च नक्षत्रे छन्दसि पुनर्वस्वोरेकवचनम् नारायण अहं वदामि विशाखयोश्च तिष्य पुनर्वस्वो
तिष्य पुनर्वस्वो नक्षत्रद्वन्द्वे बहुवचनस्य द्विवचनं नित्यं स्वरूपाणाम् एकशेष एकविभक्तौ वृद्धो यूनां तल्लक्षणाः वृद्धो यूना तल्लक्षणश्चेदेव वृद्धो यूना तल्लक्षणश्चेदेव विशेषः स्त्रीपुंश्च पुमान् स्त्रिया भ्रातृपुत्रौ स्वसृदुहितुभ्यां स्वसृदुहितृभ्यां नपुंसकमनपुंसकेनैकवच्चास्य अन्यतरस्यां पिता मात्रा श्वशुरश्वर्ष्वा त्यदादीनि सर्वैर्नित्यं ग्राम्यपशुसङ्घेष्वतरुणेषु स्त्री उपधात् छन्दसि पुनर्वस्वोः त्रयोदश इति पाणिनीयसूत्रपाठे प्रथमाध्याये द्वितीयः पादः। महोदय न श्रूयते। अत्र यदा यत् गाङ्कुटाद्युदुपधादपृक्तच्छन्दसि पुनर्वस्वोस्त्रयोदश गाङ्कुटाद्युपधादपृक्तच्छन्दसि पुनर्वस्वोस्त्रयोदश इति पाणिनीयसूत्रपाठे प्रथमाध्याये द्वितीयः पादः। धन्यवादः महोदय। इतोपि अभ्यासः करणीयः श्रीकृतिः नारायणः उभोऽपि। अस्तु महोदय। कीरवाणी प्रथमतः वक्तव्यम्। आमाम्। गाङ्गुटादिभ्योऽन्यत् विजयित् विभाषोर्णोः सार्वधातुकमपित् असंयोगाल्लिटिकित् इन्धि भवतिभ्याञ्च मृडमृद कृशक्लिशवदवसस्त्वा मृदविदमुषग्रहि स्वपि प्रत्यसंश्च इकोझल् हलन्ताच्च लिङ्सि च वात्मनेपदेषु उश्च वागमः हनहसिच् यमो गन्धने विभाषोपयमने स्थाग्भोरिच्च नक्त्वा सेट् निष्टासिं स्विदिमिदिक्ष्विदिदृशः मृषस्तितिक्षायाम् उदुपधात्मः। धन्यवादः। नमस्ते। धन्यवादः। नेक्स्ट राजगोपाल राम। 20th or 21st? 21st. 21, right? Okay. Yes.
From 21. उदुपदात् कर्मणोर अन्यन्तरस्याम् उदुपधात् भावादिकर्मणोरन्यतरस्याम् पुङक्त्वा च नोपधात् पुङक्त्वा च नोपदात् फान्ताद्वा वञ्चिलुञ्च्यर्तश्च तृषि मृषि कृषेः काश्यपस्य रलो व्यपुदाद्धलादेः व्युपदाद्धलादेः संश्च ऊकालोझर्स्वदीर्घप्लुतः अचश्च उच्चैरुदात्तः नीचैरनुदात्तः समाहारः स्वरितः तस्यादित् उद्दातमर्दरस्वम् एकश्रुति दूरात् संबुद्धौ यूङ्ख सामसु यज्ञकर्मण्यजपन् यूङ्ख सामसु उच्चैस्तरां वा वषट्कारः विभाषा छन्दसि न सुब्रह्मण्यायां स्वरितस्य तु दात्तः देवब्रह्मणोरनुदात्तः स्वरितात् संहितायामनुदात्तानाम् उद्दात स्वरित परस्य सन्नतरः अपृक्त एकाल प्रत्ययः. धन्यवादाः, सम्यक् उक्तम्. नेक्स्ट मोहिनी. धन्यवादः. We can read from the list or it is by heart? If you have by hearted, you can recite from memory. No, I have to read from the list. Then you can read. Aprikta ekala pratyayah tatpurusha samanadhikarana karmadharayah prathama nirdishtham samasa upasarjanam eka vibhakti cha purvanipate arthada dhatu rapratyayah pratipadikam kritadhitta samasascha rasvo napumsake pratipadikasyam gostriyorupasarjanasyam luktadhitta luki itgonyaha lupi yuktavad lupi yuktavavdyakti vachane visheshananam nang cha jate teha tada shishyam samgna pramanatvat lubyoga prakhyanat yoga pramane cha tada bhave darshanam syat pradhana pratyayartha vachanamarthasya pramanatvat kalopasarjane cha tulyam jatyakhyayame kasmin bahuvachanamanyatarasyam asmado
द्वयोश्च फल्गुनी प्रोष्ठ पदानां च नक्षत्रे अलं भगिनि धन्यवादाः सम्यक् उक्तम् इतोपि अभ्यासः करणीयः तावदेव धन्यवादः धन्यवादाः नेक्स्ट् चित्र नमस्कारः नमस्ते छन्दसि पुनर्वस्वोरेकवचनं विशाखयोश्च शिष्य पुनर्वस्वोर्नक्षत्रद्वन्द्वे बहुवचनस्य द्विवचनं नित्यं सरूपानामेकशेष एकविभक्तौ वृद्धो यूना तल्लक्षणश्चेदेव विशेषः स्त्रीपुंवच्च पुमान् स्त्रिया भ्रातृपुत्रौ स्वसृदुहितृभ्याम् भ्रातृपुत्रौ स्वसृदुहितृभ्याम् नपुंसकमनपुंसकेनैकवच्चास्यान्यतरस्याम् पिता मात्रा श्वशुरश्वश्र्वा यदादीनि सर्वैर्नित्यम् ग्राम्यपशुसङ्गेष्वतरुणेषु स्त्री गाङ्कुटाद्युदुपदादपृक्तश्छन्दसि पुनर्वस्वोऽस्त्रयोदश इति पाणिनीयसूत्रपाठे प्रथमाध्याये द्वितीयः पादः। उत्तमं भगिनि सम्यक् उक्तं धन्यवादाः धन्यवादः। नेक्स्ट् कविता नमस्ते। नमस्ते गाङ्कुटादिभ्यो ङितः विज इट् गाङ्कुटादिभ्यो ङिणिङित् गाङ्कुटादिभ्यो ङित् विज इट् विभाषोर्णोः सार्वधातुकमपित् असंयोगाल्लिटकित् इन्धी भवतिभ्यां च मृड मृद गुद कुश क्लिशवदवस त्वा रुदविदमुषग्रहि स्वपि प्रच्छ संश्च ईको झल् हलन्ताच्च लिङ्सि चावात्मनेपदेषु ऊश्च वागमः उश्च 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 वागमः हनः सिच् यमो गन्धने विभाषोपयमने स्थाघोरिच्च नक्त्वा सेट् निष्ठाशिं स्विदिमिदि श्विदि दृशः मृषस्तीतिक्षायाम्। धन्यवादः। नेक्स्ट मिथिला नमस्ते उदुपदाधिकर्मणोरन्यकरस्यां पूङः क्वाच नोपदार्थफान्ताद्वा वञ्चिलुञ्चिरतश्च दृशिमृषिकृशेः कास्यपस्य रलोयुपधाद्धलादे संश्च एकं क्षणं ऋषि मृषि ऋषेः तत्र वदतु पुनः ऋषिमृषिकृशेः काश्यपस्य रलोयुपधाद्धलादे संश्च धलादे सदृशमाप्रणयदे अगेन रलोयुपधाद्धलादे संश्च रलोव्युपधाद्धलादे संश्च रलोव्युपधाद्धलादे संश्च very good. ऊकालोच्छ्रश्वदीर्घप्लुतः अचश्च उच्चैरुदात्तः नीचैरनुदात्तः समाहारस्वरितः तस्यादित उदात्तमर्थः ह्रस्वम् एकश्रुतिदूरात् सम्बुद्धौ यज्ञकर्मजपन्यूखसामसु उच्चैस्तरावावषट्कारः विभाषा छन्दसि
न सुब्रह्मण्यायां स्वरितस्य तु दात्तः न देवब्रह्मणो सुब्रह्मण्याय न सुब्रह्मण्यायां स्वरितस्य तु दात्तः देवब्रह्मणोरनुदात्तः स्वरितात् संहितायामनुदात्तानाम् उदात्तस्वरितपरस्य सन्नतरः धन्यवादः सम्यक् उक्तम् नेक्स्ट् किशोर हरि ओम किशोर हरि ओम हरि ओम नमस्ते नमस्ते 41 अपृक्त एक काला प्रत्ययः तत्पुरुष समानाधिकरणः कर्मधारयः प्रथमा निर्दिष्टं समास उपसर्जनम् एक विभक्ति च पूर्व निपाते अर्थवध धातुर प्रत्यय प्रातिपदिकं कृतद्विष्ट कृतद्धितसमासाश्च ह्रस्वो नपुंसके प्रातिपदिकस्य गोस्त्रीयोरूपसर्जनस्य लुक् तद्धित् लुकि इद्गोण्याः लुपि युक्त वद्यक्तिवचने विशेषाणानां च जातेः तद्शिष्यं संज्ञा प्रमाणत्वात् लुब्योग प्रख्यानात् योग प्रमाणे च तद्भावे दर्शनं स्यात् प्रधान प्रत्ययार्थवचनमर्थस्यान्यप्रमाणत्वात् कालोपसर्जने च तुल्यं जात्याख्यायामेकस्मिन् बहुवचनम् अन्यतरस्याम् अस्मदोयोश्च द्वयोश्च फल्गुणी पुनः वदतु अस्मदोद्वयोश्च फल्गुणी प्रोष्ठपदानां च नक्षत्रे छन्दसि पुनर्वस्वोरेकवचनं धन्यवादः धन्यवादः नेक्स्ट प्रेमराज श्रूयते महोदय आं श्रूयते छन्दसि पुनर्वस्वोरुकवचनम् एकवचनं छन्दसि पुनर्वस्वोरेकवचनं छन्दसि पुनर्वस्वोरेकवचनं विशोकयोश्च विशाखयोश्च शिष्य पुनर्वस्वो नक्षत्रद्वन्द्वे बहुवचनस्य द्विवचनं नित्यं स्वरूपाणमेकशेष एकविभक्तौ विरुद्धो यूना तल्लक्षणश्चेच्च देव विशेषः वृद्धो यूना तल्लक्षणश्चेदेव विशेषः स्त्रीपुंवच्च पुमान् स्त्रिया भ्रातृपुत्रो स्वसृदिः द्रुभ्यां नपुंसकगमन भ्रातृपुत्रौ स्वसृदिः द्रुभ्यां नपुंसकमनपुंसक स्वसृदुहृद्रुभ्यां ओके महोदय
स्वसृदुहि दृप्यां नपुंसकमनपुंसकेनैक वचनास्यान् वसनास्यान् यस्य तरस्यां पिता नपुंसकमनपुंसकेनैकवच्चास्यान्यतरस्याम् नपुंसकमनपुंसकेनैकवचनास्यान् नैकवच्चास्य there is no vachana नपुंसकमनपुंसकेनैकवच्चास्यान्यतरस्याम् नैक वच्चास्यान्यतरस्याम् नपुंसकमनपुंसकेनैक नपुंसकमनपुंसकेनैक वच्चास्यान् चास्यान्यतरस्यां पिता मात्रा श्वशुरश्वश्रवा त्यदादीनि सर्वनिध्यं ग्राम्य पशुसंकेष्ववद ऋणेषु स्त्री पुनः ग्राम्य पशुसंकेष्व तरुणेषु स्त्री ओके गांकुटादि उत्पदात् अभृक्तच्च छन्दसि पुनर्वस्वोस्त्रयोदश इति पाणिनीयसूत्रपाठे प्रथमाध्याये द्वितीयपाठः पादः उत्तमं महोदय इतोपि अभ्यासः करणीयः तावदेव धन्यवादाः मेघराज सिंह नमस्कार महोदय। नमस्कारः अथ पाणिनीयसूत्रपाठे प्रथमाध्याये द्वितीयः पादः गाङ्कुटादिभ्यो इणिङ्गितः इणिङ्गित गित् विज इट् विभाषोर्णोः सार्वधातुकमपित् असंयोगाल्लिट् कित् इन्दि भवतिभ्याञ्च मृड मृद गुध कुश क्लिश वद वसः त्वा रुद विद मुष ग्रही स्वपि प्रच्छ संश्च इको झल हलन्ताच्च लिंगी सचावात्मने पदेषु लिंग सिचावात्मने पदेषु ऊश्च वागमः उश्च वागमः हनः सिच् यमो गन्धने विभाषोपयमने स्थार्घ्वोरिच्च नक्त्वा सेट् निष्ठाशिङ्गिस्वदिमिति निष्ठाश्विङ्स्विदिमिति क्ष्विदि दृशः मृषस्तितिक्षायाम् धन्यवादः सम्यक् उक्तम् इतोपि अभ्यास करणीयः धन्यवादः Thank you. Now we'll be going to the teaching session. ಕೋರ್ಸ್ ಪ್ಲಾನಿಂಗ್ ಜಾಸ್ತಿ ಓದ್ಬೋದು ಅದು யாரும் டிசைட் பண்ணி கொடுத்தாங்க ஸோ என்டையர் 1 இயர் உனக்கு e-learning வேலை தான் வச்சு கோர்ஸ்ல கோர்ஸ் டெம்ப்ளேட்ஸ் கோர்ஸ் பேஜ் இதெல்லாம் என்ன வேலையும் மெயின்டைன் பண்ணுங்க
येनाक्षरसमां नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनिये नमः। विहान् सिद्धः अस्ति वा? आम् स्नेहापि अस्ति वा? आम् अस्मि महोदय। अस्तु, प्रथमं भवती वदतु, द्वितीयभागं सः वदति। अथ पाणिनीय सूत्रपाठे प्रथमाध्याये तृतीयः पादः। अथ पाणिनीयसूत्रपाठे प्रथमाध्याये तृतीयः पादः। अथ पाणिनीयसूत्रपाठे प्रथमाध्याये तृतीयः पादः। भूवादयो धातवः। भूवादयो धातवः। भूवादयो धातवः। उपदेशे अजनुनासिक इत्। उपदेशे अजनुनासिक इत्। उपदेशे अजनुनासिक इत्। एकनिमिषम्, उपदेशे अजनुनासिक इति ब्रेक् दीयते चेत् अजनुनासिक इति वक्तव्यं, नो चेत् उपदेशे जनुनासिक इत्। उपदेशे जनुनासिक इत्। उपदेशे जनुनासिक इत्। हलन्त्यम्। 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 न विभक्तौ तु स्माः। न विभक्तौ तु स्माः। न विभक्तौ तु स्माः। आदिर्ङीटुडवः। आदिर्निटुडवः। आदिर्निटुडवः। शः प्रत्ययस्य। शः प्रत्ययस्य। शः प्रत्ययस्य। चुटु। चुटु। अशक्वतद्धिते। लशक्वदद्धिते। लशक्वतद्धिते। तस्य लोपः। तस्य लोपः। तस्य लोपः। यथासङ्ख्यमनुदेशः समानाम्। यथासङ्ख्यमनुदेशः समानाम्। यथासङ्ख्यमनुदेशः समानाम्। स्वरितेनाधिकारः। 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 अनुदात्तङित आत्मनेपदम्। अनुदात्तङित आत्मनेपदम्। अनुदात्तङित आत्मनेपदम्। भावकर्मणोः। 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 कर्तरि कर्मव्यतिहारे। कर्तरि कर्मव्यतिहारे। कर्तरि कर्मव्यतिहारे। न गतिहिंसार्थेभ्यः। न गतिहिंसार्थेभ्यः। न गतिहिंसार्थेभ्यः। यरेतरान्योन्योपपदाच्च। इतरेतरान्योन्योपपदाच्च। इतरेतरान्योन्योपपदाच्च। निर्विशः। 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 परिव्यवेभ्यः क्रियः। परिव्यवेभ्यः क्रियः। परिव्यवेभ्यः क्रियः। परिव्यवेभ्यः परिव्ययेभ्यः. So there are chances of telling vyayebhyah, vyavebhyah. These two we have to avoid. Parivyave, this vyave, the vya after vakara, yakara doesn't come so easily. Parivya vebhyah kriyah. Parivyavebhyah kriyah. परिव्यवेभ्यः क्रियः। परिव्यवेभ्यः क्रियः। विपराभ्याञ्जेः। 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 आङोदो नास्य विहरणे। आङोदो नास्य विहरणे। आङोनोदास्य विहरणे। क्रीडोऽनुसम्परिभ्यश्च। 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 समवप्रविभ्यस्तः। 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 काशनस्थेयाख्ययोश्च।
प्रकाशनस्थेयाख्ययोश्च प्रकाशनस्थेयाख्ययोश्च दोनोर्ध्वकर्मणि उदोनूर्ध्वकर्मणि उदोनूर्ध्वकर्मणि उपान्मन्त्रकरणे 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 कर्मकाच्च अकर्मकाच्च अकर्मकाच्च उद्विभ्यान्तपः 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 आङोयमहनः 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 तमोगमृत्तिप्रच्छिस्वरत्यर्तिश्रुविदिभ्यः समोगं ऋच्छिप्रच्छस्वरत्यर्तिश्रुविदिभ्यः क्षम्यताम्। समोगमृच्छि प्रच्छि समोगं ऋच्छिप्रच्छिस्वरत्यर्तिश्रुविदिभ्यः समोगं ऋच्छिप्रच्छिस्वरत्यर्तिश्रुविदिभ्यः निसमुपविभ्यो ह्वः निसमुपविभ्यो ह्वः निसमुपविभ्यो ह्वः बन्धनावक्स्पर्धायामाङः स्पर्धायामाङः स्पर्धायामाङः गन्धनावक्षेपणसेवनसाहसिक्यप्रतियत्नप्रकथनोपयोगेषु क्रियः गन्धनावक्षेपणसेवनसाहसिक्यप्रतियत्नप्रकथनोपयोगेषु कृञः गन्धनावक्षेपणसेवनसाहसिक्यप्रतियत्नप्रकथनोपयोगेषु कृञः अधेः प्रसहने अधेः प्रसहने अधेः प्रसहने वेशब्दकर्मणः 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 अकर्मकाच्च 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 सम्माननोत्सञ्जनाचार्यकरण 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 ज्ञानभृतिविगणनव्ययेषु नियः ज्ञानभृतिविगणनव्ययेषु नियः ज्ञानभृतिविगणनव्ययेषु नियः कर्तृस्थे च शरीरे कर्मणि कर्तृस्थे च शरीरे कर्मणि कर्तृस्थे च शरीरे कर्मणि वृत्तिसर्गतायनेषु क्रमः वृत्तिसर्गतायनेषु क्रमः वृत्तिसर्गतायनेषु क्रमः उपपराभ्याम् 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 आङ उद्गमने आङ उद्गमने आङ उद्गमने वेः पादविहरणे वेः पादविहरणे वेः पादविहरणे प्रोपाभ्यां समर्थाभ्याम् प्रोपाभ्यां समर्थाभ्यां प्रोपाभ्यां समर्थाभ्याम् अनुपसर्गाद्वा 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 अपह्नवेज्ञः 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 अकर्मकाच्च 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 सम्प्रतिभ्यामनाध्याने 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 भासनोपसम्भाषाज्ञान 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 यत्नविमत्युपमन्त्रणेषु वदः यत्नविमत्युपमन्त्रणेषु वदः यत्नविमत्युपमन्त्रणेषु वदः व्यक्तवाचां समुच्चारणे व्यक्तवाचां समुच्चारणे व्यक्तवाचां समुच्चारणे अनोरकर्मकात् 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 विभाषा विप्रलापे विभाषा विप्रलापे विभाषा विप्रलापे अवाद्ग्रहः अवाद्ग्रह अवाद्ग्रह अवाद्ग्रह
समः प्रतिज्ञाने समः प्रतिज्ञाने समः प्रतिज्ञाने we can Did you hear the play? Neha, did you hear the audio play? आं महोदय Yeah. Somehow audio got triggered. So I hope since the audio got triggered, I hope all of us have purchased the audio. That is Professor Nagendra Pavan has done that work. So we were on Propabhyam. So where were we? Taneha? Wave Pada समः Vihane. प्रतिज्ञाने Samapratigna. Udashtarasta karmakat. उदश्चरस्सकर्मकात् उदश्चरस्सकर्मकात् Samastritiya yuktat. समस्तृतीयायुक्तात् Danascha sachet chaturcharthe. दानश्च सा चेच्चतुर्थ्यर्थे दानश्च सा चेच्चतुर्थ्यर्थे Upadyamasvakarane. उपाद्यमस्वकरणे Nyashrusmridrisham sanaha. न्याश्रुस्मृदृशां सनः न्याश्रुस्मृदृशां सनः Nanorgyaha. नानोऽज्ञः नानोऽज्ञः Pratyanghyam shruvaha. प्रत्याङ्भ्यां श्रुवः प्रत्याङ्भ्यां श्रुवः Shadeshitaha. शदेशितः शदेशितः Mriyaterlunglingoscha. म्रियतेर्लुङ्लिङोश्च म्रियतेर्लुङ्लिङोश्च Purvavatsanaha. पूर्ववत्सनः पूर्ववत्सनः Am pratyayavat kriyonuprayogasya. आं प्रत्ययवत्कृञोऽनुप्रयोगस्य आं प्रत्ययवत्कृञोऽनुप्रयोगस्य Propabhyam yujera yajnapatreshu. प्रोपाभ्यां युजेरयज्ञपात्रेषु प्रोपाभ्यां युजेरयज्ञपात्रेषु Samahakshnuvaha. समः क्ष्णुवः समः क्ष्णुवः Bhujo navane. भुजो न वने भुजो न वने Nerano yatkarmano chet. नेरणौ यत्कर्मणौ चेत् नेरणौ यत्कर्मणौ चेत् Sakartanadhyane. सकर्तानाध्याने सकर्तानाध्याने Bhismyor hetu bhaye. भीष्म्योर्हेतुभये भीष्म्योर्हेतुभये Gridivantyof pralambhane. गृधिवन्त्योः प्रलम्भने गृधिवन्त्योः प्रलम्भने Liyasammananashalini karanayoscha. लियः सम्माननशालीनीकरणयोश्च लियः सम्माननशालीनीकरणयोश्च Ithyopapadat kriyobhyase. मिथ्योपपदात् कृञोऽभ्यासे मिथ्योपपदात् कृञोऽभ्यासे Swaritanitah kartrabhipraye kriya phale.
स्वरितनितः कर्तृभिप्राये क्रियाफले स्वरितनितः कर्तृभिप्राये क्रियाफले अपाद्वदः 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 निचश्च नीचश्च नीचश्च समुदाङ्भ्यो यमो ग्रन्थे समुदाङ्भ्यो यमो ग्रन्थे समुदाङ्भ्यो यमो ग्रन्थे अनुपसर्गाज्ञः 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 विभाषोपपदेन प्रतीयमाने विभाषोपपदेन प्रतीयमाने विभाषोपपदेन प्रतीयमाने शेषात् कर्तरि परस्मैपदम् शेषात् कर्तरि परस्मैपदम् शेषात् कर्तरि परस्मैपदम् अनुपराभ्यां क्रियः अनुपराभ्यां कृञः अनुपराभ्यां कृञः अभिप्रत्यतिभ्यः क्षिपः अभिप्रत्यतिभ्यः क्षिपः अभिप्रत्यतिभ्यः क्षिपः धन्यवादः विहान प्राद्वहः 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 परेर्मृषः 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 व्याङ्परिभ्यो रमः व्याङ्परिभ्यो रमः व्याङ्परिभ्यो रमः उपाच्च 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 विभाषा कर्मकात् विभाषा कर्मकात् विभाषा कर्मकात् बुधयुधनशजनेङ् पृद्रुश्रुभ्योनेः बुधयुधनशजनेङ् पृद्रुसृभ्योणेः बुधयुधनशजनेङ् पृद्रुसृभ्योणेः निकरणचलनार्थेभ्यश्च निगरणचलनार्थेभ्यश्च निगरणचलनार्थेभ्यश्च अणावकर्मकात् तवत्कर्तृकात् अणावकर्मकाच्चित्तवत्कर्तृकात् अणावकर्मकाच्चित्तवत्कर्तृकात् नपादम्यान्यमान्यस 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 परिमुहरुचिनृतिवदवसः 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 वाक्यशः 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 द्युद्भ्यो लुङि द्युद्भ्यो लुङि द्युद्भ्यो लुङि वृद्भ्यस्य तनोः वृद्भ्यस्य सनोः वृद्ध्यस्य सनोः लुटि च क्लृपः लुटि च क्लृपः लुटि च क्लृपः भूवादयः क्रीडोनुवे पादम्रियते प्राद्वहस्त्रयोदश भूवादयः क्रीडोनुवेः पादं रियतेः भूवादयः क्रीडोनुवेः पादं रियतेः प्राद्वहस्त्रयोदश भूवादयः क्रीडोनुवेः पादं रियतेः प्राद्वहस्त्रयोदश इति पाणिनीयसूत्रपाठे प्रथमाध्याये तृतीयः पादः इति पाणिनीयसूत्रपाठे प्रथमाध्याये तृतीयः पादः इति पाणिनीयसूत्रपाठे प्रथमाध्याये तृतीयः पादः अस्तु धन्यवादः स्वस्ति कक्षां समापयामः स्वस्ति प्रजाभ्यः परिपालयन्तां न्यायेन मार्गेण महीं महिषाः गोब्राह्मणेभ्यः शुभमस्तु नित्यं लोकाः समस्ताः सुखिनो भवन्तु सर्वेभ्यः नमस्कारः राम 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 नेक्स्ट वीक class will continue. Please practice Tritiya Pada again.
fourth pada. I will start teaching fourth pada further next week. धन्यवादाः. राम राम.